अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाः अद्य दिवसीयोपाख्याने कालिदासविरचितकुमारसम्भवमहाकाव्यस्य प्रथमसर्गस्य 3 श्लोकाः सम्प्रति व्याख्यायन्ते। तत्र प्रसन्नदिक् पांसुविविक्तवातं शङ्खस्वनानन्तरपुष्पवृष्टि शरीरिणां स्थावरजङ्गमानां सुखाय तज्जन्मदिनं बभूव इति 22 श्लोकः विद्यते। एतावत्पर्यन्तं कालिदासेन भगवत्याः जन्मवृत्तान्तं पीठिकारूपेण उपन्यस्तमासीत् यत् तां जन्मने शैलवधूं प्रपेदे इति। या योगविसृष्टदेहा पूर्वस्मिन् जन्मनि महादेवस्य पत्नीत्वेन आसीत् सतीति नाम्ना दाक्षायणीति नाम्ना, सैव तावत् लोककल्याणार्थं जन्म अप्राप्नोत्। कुत्र इति चेत् हिमालयमेनयोः सुतात्वेन अपत्यत्वेन सा जन्म अलभत इति एतावत्पर्यन्तं कथितमासीत्। तत्र तस्याः जन्मानन्तरं लोके तज्जन्मदिने कीदृशी अवस्था आसीत्, को वा विशेषः लोके आसीत् इति सम्प्रति कालिदासः वर्णयति। प्रायेण यदा कदापि भगवदवतारः लोके भवति चेत् तदा सर्वदापि लोके सहजतया एव काचिदपूर्वा शोभा सञ्जायते। तत्तु प्रायेण सर्वैरपि कविभिः, वाल्मीकिर्वा अस्तु व्यासो वा भवतु, तैः सर्वैरपि महापुरुषाणाम् अवतरणकाले प्रकृतिमण्डलस्य या शोभा, या कान्तिः, यो विशेषः आसीत्, तं विशेषं, तां शोभां, तां कान्तिं नूनमेव वर्णितवन्तः। तस्मादत्र इमामेव परम्परां निर्वहन् कालिदासोऽपि भगवत्याः अवतरणकाले यस्मिन् दिने सा अवतारिता अभूत् तदेव दिनं तस्याः जन्मदिनम् इति वयं मन्यामहे। तज्जन्मदिनं किम् अभवत्, लोकानां कृते किम् अकरोत् तस्याः जन्मदिनम् इति। प्रायेण लोके सर्वेपि मानवाः स्वकीयं जन्मदिनं बहु मन्यन्ते, मौढ्यात् मौढ्याद्वा। किन्तु तेषामेव जन्मदिनं लोकक्षेमाय भवति ये महापुरुषाः सन्ति, अथवा ये भगवदंशसञ्जाताः सन्ति, अथवा भगवतः एव अवतरणदिनं जन्मदिनं लोकमङ्गलाय भवति, नान्येषाम् इति तु सिद्धान्तः। तत्र प्रमाणम् इदं श्लोकं कालिदासविरचितं विद्यते। अस्तु तावत् अस्य श्लोकस्य अन्वयः इत्थं विद्यते। तज्जन्मदिनं, तस्याः भगवत्याः जन्मदिनं स्थावरजङ्गमानां शरीरिणां सुखाय बभूव इति तु प्रधानं वाक्यं विद्यते। कथं, तत्र हेतुः किं, सुखकारणानि कानि इत्यत्र 3 विशेषणानि अत्र कालिदासेन प्रदत्तानि। प्रसन्नदिक् पांसुविविक्तवातं शङ्खस्वनानन्तरपुष्पवृष्टि इति विशेषणत्रयमिदं जन्मदिनम् इत्यत्र अन्वेति। तस्याः जन्मदिनं स्थावरजङ्गमानां, स्थावराणां, गिरिगुह वृक्षादीनां विषयाणां, जङ्गमानां मनुष्यमृगपक्षीणां, एतेषां सर्वेषामपि जन्तूनां शरीरिणाम् अर्थात् शरीरभाजां। तत्र सर्वे जन्तवः शरीरमाप्नुवन्ति, मनुष्याः अपि शरीरमाप्नुवन्ति, किन्तु तत्र मानवदेहस्य
मानवशरीरस्य अस्ति किञ्चित् वैशिष्ट्यम् इत्यवगन्तव्यम्। अस्तु तावत् तत्तु विषयान्तरं स्यात्। प्रकृतमनुसरामः। स्थावरजङ्गमानां सर्वेषामपि जन्तूनां शरीरिणाम् अर्थात् सर्वेषामपि जीवानां जीवकोटीनां कृते तस्याः भगवत्याः जन्मदिनं जनिदिनं प्रसन्नदिक् सुखाय बभूव। तत्तु अवश्यं हितमकरोत्। भगवत्याः जन्मदिनं सर्वेषामपि जीवानां कृते हितम् अकरोत् इति तु सत्यं। कथं हितमकरोत्, कथं सुखं जनयामास इति चेत् प्रसन्नदिक्त्वात्, पांसु विविक्तवातत्वात्, शङ्खस्वनानन्तरपुष्पवृष्टित्वात् इति हेतुः अत्र उपन्यस्तः। अस्य विशेषणत्रयस्य हेतुत्वेनैव अध्यवसायो ज्ञातव्यः इति तु विशेषः। प्रसन्नदिक् यदा तस्याः जन्म अभूत् तदा सर्वाः दिशः प्रसन्नाः आसन् इत्यर्थः। दिशां प्रसन्नत्वं कथं व्याकुर्मः इति चेत् न तत्र क्रूराः आतपमेघावरण इत्यादि रहिताः आसन् इत्यर्थः। न तत्र मेघाच्छादनमासीत्, न तत्र उल्कापाताः आसन् इत्यादयः विषयाः दिशां प्रसन्नत्वं ज्ञापयन्ति। एवं दिशां प्रसन्नत्वमपि तस्याः भगवत्याः जन्मदिने अवसरे आसीत् इति अवगन्तव्यम्। द्वितीयं विशेषणं विद्यते पांसु विविक्तवातुं। पांसवः रजोकणाः अथवा रजःकणाः। तेषां रजःकणानामपि तत्र वाते वायौ स्थितिः नासीत् इत्यर्थः। अर्थात् यदा वायुर्वाति स्म तस्मिन् दिने, तस्याः जन्मदिने यदा वायुः वाति स्म तदा तस्मिन् वायौ एते पांसवः, एते रजःकणाः विरहिताः आसन्, न आसन् तत्र इत्यर्थः। तस्मात् मन्दमारुतवत् सः वायुः वाति स्म इत्यर्थः। तेनैव कश्चन प्रसन्नताविशेषः मनसि सञ्जायते इत्यपि अवगन्तव्यम्। अपि च शङ्खस्वनानन्तरपुष्पवृष्टि। भगवत्याः जन्मदिनम् अधिकृत्य देवलोके शङ्खनादः सञ्जातः। शङ्खनादानन्तरं स्वनः शब्दः, शङ्खस्य शब्दानन्तरं शङ्खनादादनन्तरं पुष्पवृष्टिरपि सञ्जाता इत्यर्थः। एवम् अत्र प्रसन्नदिक् इत्यनेन त्वगिन्द्रियसुखं पांसु विविक्तवातमित्यनेन त्वगिन्द्रियस्य हितत्वम् उक्तं। प्रसन्नदिक् इति विशेषणेन नेत्रयोः आनन्दं, नेत्रयोः हितमुक्तं। तथैव शङ्खस्वनम् इत्यनेन श्रोत्रेन्द्रियस्य, पुष्पवृष्टि इति शब्देन घ्राणेन्द्रियस्य च सुखम् उक्तम्। अनेनैव प्रकारेण अस्यामेव सरण्याम् अत्र विवरणकाराः लिखन्ति यत् विद्यामाधवाख्यः कश्चन व्याख्याकारः कुमारसम्भवस्य स तु एवम् अवादीत् यत् आकाशदेशात् दिव्यकुसुमेषु पतत्सु किमिदम् इति ऊर्ध्वम् अवलोकयतां जनानां यदा पुष्पवृष्टिरभूत् तदा सर्वेपि जन्तवः ऊर्ध्वम् अवलोकयन् यदा ते ऊर्ध्वं दृष्टवन्तः तदा किमभूदिति चेत् जनानाम् आस्ये दिव्यमकरन्दबिन्दुपतनात्। दिव्यानि यानि पुष्पाणि सन्ति तेभ्यः पुष्पेभ्यः दिव्यं मकरन्दमपि अधो निपतत्। तन्मकरन्दस्य तदमृतस्य जिह्वे पानात् आस्वादनात् जिह्वेन्द्रियस्यापि प्रीतिः अर्थादेव सञ्जायते इति विद्यामाधवः आह इति विवरणकाराः आहुः। अनेन किं ज्ञायते इति चेत् पञ्चेन्द्रियाणामपि सौख्यम् अभूत्, हितम् अभूत् इत्यर्थः। इन्द्रियहितकारी न केवलं कस्यचित्, न केवलं केषाञ्चित्, अपि तु सर्वेषामपि जन्तूनां भगवत्याः जन्मदिनम् इन्द्रियहितकारी अभवत् इत्यर्थः। यदा इन्द्रियाणामेव हितम् आचरति तस्याः जन्मदिनं तर्हि का कथा अन्तःकरणवृत्तीनाम्
इति तु स्वयमेव ऊह्यम्। अर्थात् अन्तःकरणानां तु अन्तःकरणचतुष्टयस्य चित्तवृत्तीनां बुद्ध्यादीनाम् अन्तःकरणानां च अवश्यमेव नूनमेव तत्र प्रसन्नता सञ्जायते भगवत्याः जन्मना इति तु अवगन्तव्यमेव, इति तु अर्थादेव सिद्धम्। यदा भगवत्याः जन्मना पञ्चेन्द्रियाणामपि सर्वेषामपि जन्तूनां पञ्चेन्द्रियाणां कृते सौख्यं चेत् सञ्जायते, तर्हि किमु वक्तव्यं, तत्र अन्तःकरणानामपि सुखं सञ्जायते इति अवश्यमेव सञ्जायते इति कालिदासस्य अभिप्रायः विद्यते इति अवगन्तव्यम्। अस्तु, तावत् अग्रे सरामः। तया दुहित्रा सुतरां सवित्री स्फुरत्प्रभामण्डलया चकाशे विदूरभूमिर्नवमेघशब्दात् उद्भिन्नया रत्नशलाकयेव। तया दुहित्रा सुतरां सवित्री स्फुरत्प्रभामण्डलया चकाशे विदूरभूमिः नवमेघशब्दात् उद्भिन्नया रत्नशलाकया इव इति तु अस्य श्लोकस्य अन्वयः विद्यते। सवित्री, सवित्री अर्थात् जनयित्री, प्रसवित्री, मेना इत्यर्थः। सवित्री तया दुहित्रा, तया दुहित्रा भगवती रूपेण अथवा दुहितृरूपेण आविर्भूता या भगवती तया भगवत्या इत्यर्थः। दुहित्रा दुहितृरूपेण विद्यमानया तया भगवत्या सुतराम् अवश्यमेव नूनमेव अत्यर्थं चकाशे शोभते स्म। शुशोभा, शोभाम् अप्राप्नोत् इत्यर्थः। का शोभाम् अप्राप्नोत् इति चेत् मेना शोभाम्, अधिकां शोभाम् अप्राप्नोत्। यतोहि तस्याः एव सुतात्वेन भगवती तस्याः गृहे अवतरिता अभूत्, तस्मात् मेनायाः कृते महद्वैशिष्ट्यं महत्सौभाग्यमिदम् इति कालिदासः कथयति। तत्र इदं तु प्रधानं वाक्यम्, उपमेयमिदं। तया दुहित्रा सा सवित्री सुतरां चकाशे इति तु उपमेयवाक्यम्। उपमानम् एतत् कृते कालिदासः प्रदास्यति। कथितं तेन विदूरभूमिः नवमेघशब्दात् उद्भिन्नया रत्नशलाकया इव स्फुरत्प्रभामण्डलया तया दुहित्रा सा सवित्री सुतरां चकाशे इत्यर्थः। अत्र विवरणकाराः आहुः यत् स्फुरत्प्रभामण्डलया इति एतत् पदं यद्विद्यते, इदमेव पदम् अत्र साधारणधर्मत्वेन उपन्यस्तं, तस्मादत्र पूर्णोपमा विद्यते इति अवगन्तव्यमिति। अस्तु, विदूरभूमिः। केयं विदूरभूमिः इति चेत् विदूरो नाम रत्नोद्भवस्थानम्। यत्र रत्नानां जन्म भवति तदेव विदूर इति पर्वतस्य नामधेयं। पर्वतविशेषः विदूरो नाम पर्वतविशेषः, स तु रत्नोद्भवस्थानभूतः इति प्रसिद्धः। अस्ति शैलो विदूराख्यः पर्यन्ते तत्र काचना महीरत्नाकरीभूता वैदूर्यं यत्र जायते। तस्मादेव रत्नस्य, रत्नविशेषस्य वैदूर्यमिति नामधेयं भवति। वैदूर्यं विदूरदेशे जनितं यद्रत्नं तस्य वैदूर्यम् इति नाम। इदं तु भोजराजस्य संवादमपि तत्र विवरणकारैः दत्तम्। अस्ति शैलो विदूराख्यः पर्यन्ते तत्र काचन महीरत्नाकरीभूता वैदूर्यं तत्र जायते। हिमालयोऽपि अत्र विदूरभूमिरेव अस्ति खलु। हिमालयस्य पत्नी अपि विदूरभूमित्वेन प्रसिद्धा, रत्नभूमित्वेन प्रसिद्धा। अपत्यरत्नं सञ्जातं यथा विदूरभूमौ सञ्जायमानम् उत्पद्यमानं रत्नं वैदूर्यमिति, तच्च महत्प्रसिद्धिम् अपि च सौष्ठवं सौन्दर्यं च लोके प्राप्नोति। तद्वत् हिमालयमेनयोः सुतारत्नम् इयं भगवती अपि प्रसिद्धिं प्राप्ता, प्रसिद्धिम् आप्तवती इति अभिप्रायः। अस्तु, विदूरभूमिः नवमेघशब्दात्। तत्र कश्चन विशेषः विद्यते यत् मेघशब्देन जायन्ते तत्र रत्ननवाङ्कुराः। तस्यां विदूरभूमौ अथवा तस्मिन् विदूरपर्वते
यदा मेघाः गर्जन्ति मेघगर्जनात् रत्नानि जायन्ते इत्यर्थः। मेघशब्देन जायन्ते तत्र रत्ननवाङ्कुराः, रत्नानां नवाङ्कुराणि तत्र जायन्ते इत्यर्थः। तदेव कथितं कालिदासेन नवमेघशब्दात् नूत्नां मेघानां नादेन शब्देन शब्दाद्धेतुना रत्नशलाकया उद्भिन्नया इव, उद्भिन्नया निर्गच्छत्या इत्यर्थः। भूमिं भित्त्वा बहिरागच्छन्त्या रत्नशलाकया इव, रत्नशलाका रत्नाङ्कुरम् इत्यर्थः। अत्र उद्भिन्नया इति पदेनैव भगवत्याः उत्पत्तिः अत्र कथिता। कालिदासस्य उपमा दार्ढ्यम्, उपमा दृष्टिः ईदृशी महती विद्यते, ईदृशी सूक्ष्मा च विद्यते यत् वारं वारं तस्य अनुसन्धानेनैव तस्य महत्त्वं, तस्य गभीरता उभयमपि ज्ञातुं शक्नुमः। नो चेत् स्थूलया दृष्ट्या कालिदासस्य उपमां ज्ञातुं न शक्नुमः इत्येव मतिः। अस्तु, यथा उद्भिन्ना रत्नशलाका, यथा रत्नशलाका विदूरभूमौ मेघगर्जनेन उद्भिन्ना भवति, तथा च प्रकाशमानेन प्रभामण्डलया प्रभया भासेन प्रकाशते च, एवमेव अत्रापि सा सवित्री अर्थात् सा भूमिः यथा विदूरभूमिः, विदूरभूमौ मेघगर्जनं तु उपरि जायते, विदूरपर्वते जायते, विदूरपर्वतं रत्नं तु विदूरभूमौ प्राप्यते। अत्र विदूरपर्वतः हिमालयपर्वतेन सह उपमितः, विदूरभूमिः मेनया सह उपमिता, रत्नशलाका भगवत्या सह उपमिता इति अवगन्तव्यम्। एतादृशेषु उपमावाक्येषु महत्सौन्दर्यं कालिदासेन निक्षिप्तम् इति अवगन्तव्यम्। अस्तु, स्फुरत् शोभमानं प्रभामण्डलं मण्डलाकारा प्रभा यस्यां सा, एतादृशया प्रभया मण्डलाकारया प्रभया चकाशमाना, विराजमाना, शोभमाना सा अभूत् इत्यर्थः। मेना दुहित्रा पुत्र्या भगवती रूपेण, भगवती पुत्रीरूपेण विद्यमाना विद्यते, तस्मात् तया दुहित्रा, तया पुत्र्या मेना अतीव चकाशे शोभाम् आप्नोत्। यथा विदूरभूमिः मेघशब्दात् उद्भिन्नया रत्नशलाकया इव, रत्नाङ्कुरेण यदा रत्नानि अङ्कुरितानि भवन्ति खलु विदूरभूमौ, तदा विदूरभूमेः काचन अपूर्वा अलौकिकी शोभा सञ्जायते। तद्वदेव अत्रापि यदा भगवती स्वयमेव मेनायां जन्म अलभत, तदा तस्याः मेनायाः शोभापि इतोप्यतिशयेन अधिकं सञ्जाता इति अवगन्तव्यम् इति अस्य श्लोकस्य तात्पर्यं विद्यते। अस्तु, तावत् अग्रे सरामः। दिने दिने सा परिवर्धमाना लब्धोदया चान्द्रमसीव रेखा पुपोषलावण्यमयान् विशेषान् ज्योत्स्नान्तराणीव कलान्तराणि। अत्र अन्वयः एवं विधातव्यः। तत्र अन्वयकरणे एव प्रकाशिकाकारैः विवरणकारैश्च विशिष्य कश्चन शास्त्रार्थः प्रस्तुतः। तस्य शास्त्रार्थस्य निष्कर्षरूपेण इदं तावत् निर्णीतम् अयमेव अन्वयः स्यादिति। लब्धोदया चान्द्रमसी रेखा इव दिने दिने परिवर्धमाना सा ज्योत्स्नान्तराणि कलान्तराणि इव लावण्यमयान् विशेषान् पुपोष इति तु अन्वयः विद्यते। अस्तु, प्रत्येकं पदं पश्यामः। अत्र वाक्योपमा विद्यते इति विवरणकाराः आहुः। दण्डी प्रतिपादितक्रमेण अत्र वाक्योपमा विद्यते इति अवगन्तव्यम्। अस्तु, लब्धोदया, लब्धा अर्थात् प्राप्ता, उदयः आविर्भावः, प्राप्तः उदयः आविर्भावः सूर्यात् पृथग्भावश्च यया सा लब्धोदया। का लब्धोदया, उदयं का लब्धवती इति चेत् चान्द्रमसी रेखा। चान्द्रमसी रेखा
कला इत्यर्थः। रेखा अर्थात् कला, चन्द्रस्य कला, चन्द्रमसः कला तत्र उदयं प्राप्ता इत्यर्थः। अत्र ज्योतिषस्य कश्चन विषयः प्रस्तुतः। ज्योतिषशास्त्रे उक्तं यथा भानोः समासन्नतया ग्रहाणाम् अदर्शनं यत् तदिह अस्तमुक्तं, ततश्च तेषां रविदूरगत्या यद्दर्शनं स्यात् उदयं तदाहुः। ग्रहाणाम् उदयः, ग्रहाणाम् अस्तम् इति विशेषद्वयं विद्यते, विषयद्वयं विद्यते। ग्रहाणाम् उदयः इति कदा वक्ष्यामः इति चेत् यदा ते ग्रहाः रवेः दूरात् दृश्यमाना भवन्ति, निर्गच्छन्तः दृश्यन्ते, तदा तेषाम् उदयः इति कथयामः। यदा ते रविणा सह समागताः भवन्ति ग्रहाः, तदा तेषाम् अस्तमनम् इति कथयामः इति तु ज्योतिषस्य अभिप्रायः। बुधप्रकाशो जगदप्रकाशः इति तस्मादेव ज्योतिषे काचन प्रसिद्धा उक्तिः विद्यते। बुधस्य रवेः अत्यन्तनिकटविद्यमानत्वात् सर्वदापि तस्य अस्तत्वं सञ्जायते इत्यर्थः। ग्रहाणाम् अस्तत्वं तु इदमेव यत् तेषां रविणा साकं विद्यमानत्वं, रविणा सह विद्यमानत्वं। चन्द्रोऽपि रविणा सह विद्यते, कदा इति चेत् अमावास्यायां, तदा तस्य अस्तं भवति। किन्तु प्रतिपदि, शुक्लपक्षस्य प्रतिपदि चन्द्रमाः उदयं प्राप्नोति, सूर्यात् भिन्नत्वमपि प्राप्नोति, पृथक्त्वमपि प्राप्नोति। योऽयं पृथग्भावः, चन्द्रमसः सूर्याद्यः पृथग्भावः, सः पृथग्भावः एव उदयः इति व्यवह्रियते। तस्मात् लब्धोदया, लब्धः प्राप्तः उदयः, यया कया प्राप्तः उदयः, चान्द्रमस्या रेखया इत्यर्थः। तस्मात् लब्धोदया चान्द्रमसी रेखा इव। यथा चान्द्रमसी रेखा, यथा चन्द्रसम्बन्धिनी रेखा कला सूर्याद् उदयं प्राप्नोति, उदयं प्राप्य किं भवति, दिने दिने प्रतिदिनं परिवर्धमाना, अभिवर्धते च। यथा शुक्लपक्षे चन्द्रस्य कलाः अभिवर्ध्यन्ते, एवमेव सा अर्थात् सा भगवती पार्वती अपि ज्योत्स्नान्तराणि, ज्योत्स्नया, ज्योत्स्नाचन्द्रिका, चन्द्रिकया आच्छादितानि इत्यर्थः। अत्र अन्तरशब्दस्य बहवः अर्थाः सन्ति। मध्ये वस्त्रे तथा छिद्रे व्यवधाने अन्तरात्मनि अवकाशे बहिर्योगे विशेषे वयवेन्तरम्। अन्तरम् इति शब्दं येषु अर्थेषु प्रयुज्यते इति हलायुधकोशकाराः आहुः। तमर्थं मनसि निधाय अत्र अन्तरशब्दं द्विवारं प्रयुक्तं कालिदासेन। कवेः यत् कोशबलम् इति कथयन्ति, निपुणता इति मम्मटेन यदुक्तं, वैदग्ध्यम् इति यदुच्यते, व्युत्पत्तिरिति यत् कथ्यते, तत्सर्वमपि कालिदासस्य श्लोकेन अनेनैव ज्ञातुं शक्नुमः। यद् एकमेव शब्दम् अर्थद्वयेषु तेन प्रयुक्तं, युगपदेव, ज्योत्स्नान्तराणि कलान्तराणि इति। अत्र ज्योत्स्नान्तराणि इत्यत्र अन्तरशब्दस्य अन्यो अर्थः, कलान्तराणि इत्यत्र विद्यमानस्य अन्तरशब्दस्य अन्यो अर्थः इति अवगन्तव्यम्। अस्तु तावत् इत्थं प्रकारेण चान्द्रमसी रेखा, चन्द्रस्य कला लब्धोदया उदयं प्राप्य दिने दिने प्रतिदिनं यथा परिवर्धमाना भवति, तद्वत् सा पार्वती अपि ज्योत्स्नान्तराणि, चन्द्रिकया आच्छादितानि कलान्तराणि इव, कलान्तराणि कलारूपान् अवयवान् इव। अत्र अन्तरशब्दः अवयवार्थे प्रयुक्तः। कला तावत् चन्द्रस्य अवयवरूपा विद्यते। सा च कला ज्योत्स्नया आच्छादिता भवति। ज्योत्स्नान्तराणि कलान्तराणि भवन्ति। कलान्तराणि कलारूपाणि अवयवानि। एते कलारूपाः अवयवाः ज्योत्स्नान्तराणि भवन्ति। ज्योत्स्नान्तराणि अर्थात् ज्योत्स्नया चन्द्रिकया आच्छादितानि भवन्ति। न तु एतावदेव, ज्योत्स्नान्तराणि कलान्तराणि इव। ज्योत्स्नया आच्छादितानि कलारूपाणि अवयवानि इव
लावण्यमयान् लावण्ययुक्तान् किन्नाम लावण्यम् अवयवसंस्थानविशेषाभिव्यङ्ग्यं निखिलावयवेभ्यो व्यतिरिक्तं यत्किञ्चित् तत्त्वान्तरं लावण्यम् इति अभिनवगुप्तपादाः तत्र धन्यालोकलोचने आहुः। अपि च अस्ति अन्यदपि तावत् लावण्यशब्दस्य विवरणं मुक्ताफलेषु छायायाः तरलत्वमिवान्तर प्रतिभाति यदङ्गेषु तल्लावण्यमिहोच्यते। विभाति लावण्यमिवाङ्गनासु इति ध्वनिकारः आह। लावण्यं नाम किञ्चित् अलौकिकं वस्तु, तस्य वर्णनं वा कर्तुं न शक्नुमः, तत्तु केवलम् अनुभोक्तुं शक्नुमः तावदेव। तस्य कदापि दृष्टिगोचरत्वमपि न सञ्जायते। लावण्यं नाम इदम् इति प्रत्यक्षम् इन्द्रियैः दर्शनं कर्तुं न शक्नुमः इत्यभिप्रायः। तादृशलावण्यमयान् लावण्ययुक्तान् लावण्यप्रचुरान् इत्यर्थः। लावण्यमयान् विशेषान् विशेषान् इत्यत्र विशेषशब्दस्य को अर्थः इति चेत् विशेषान् अवयवान् इत्यर्थः। विशेषान् अर्थात् अवयवान् पुपोष पोषयामास। अर्थात् सापि यथा चन्द्रसम्बन्धिनी रेखा सूर्यात् पृथग्भूता उदयं प्राप्ता सती प्रतिदिनं परिवर्धमाना चन्द्रिकया स्वान् अवयवान् कलारूपान् स्वान् अवयवान् पालयति पोषयति अभिवर्धते च, एवमेव सा भगवती पार्वती अपि लब्धोदया जन्म प्राप्ता सती जन्म लभ्य प्रतिदिनं सा अभिवृद्धिं गता। कथमभिवृद्धिं गता इति चेत् यथा चन्द्ररेखा शुक्लपक्षे उदयं प्राप्य प्रतिदिनम् अभिवृद्धिं प्राप्नोति, तद्वदेव पार्वती भगवती अपि अभिवृद्धिं प्राप्ता इत्यर्थः। अस्तु, एतावत्पर्यन्तम् अस्य श्लोकस्य व्याख्यानं कृतम्। अत्र इव शब्दः द्विवारं प्रयुक्तः। एकानेकेव शब्दत्वात् सा तु वाक्योपमा द्विधा इति दण्डीवचनं। वाक्यार्थेनैव वाक्यार्थः कोऽपि यद्युपमीयते, एकेन वाक्यार्थेन अन्यो वाक्यार्थः यदा उपमीयते तदा तस्य वाक्योपमात्वम् इति सम्भवति इति तत्र दण्डिना प्रोक्तं। तत्प्रकारेण अत्र वाक्योपमालङ्कारः अपि विद्यते इति उक्त्वा विरमामि। धन्यवादाः।